नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः नमो नमः भवे भवे नाति भवे भवस्व मां सर्वसाधात्रशमनं श्रेयोश्चाचार्येश्वरे एवमेव त्वयाचार्यमस्मद्वैर्विनाशनम् विदेहि शतान्नाशं विदेहि परमुच्यतेः रूपं देहि जयं देहि यशो देहि दिविषो देहि सौभाग्यमारोग्यं देहि ते परं सुखं रूपं देहि जयं देहि यशो देहि